सौजन्येन संस्कृतपरिषदा आयोज्यमानायां वेदविज्ञानशतव्याख्यानमालायाम् अद्य षट्पञ्चाशत्तमं व्याख्यानं वर्तते। व्याख्यानविषयः ह्यस्तनविषयस्य अनुवर्तनमेव बृहदारण्यकोपनिषत् द्वितीयभागः। तत्र अवशिष्टविषयान् अधिकृत्य अस्माकं संस्कृतपरिषदः आह्वानम् अङ्गीकृत्य अस्मान् उद्बोधयितुम् अत्र आभासीयपटले समुपस्थिताः आचार्य पेन्ना मधुसूदन महोदयाः तेभ्यः संस्कृतपरिषत् पक्षतः एवं सभापक्षतश्च स्वागतं व्याहरामि। महोदय, भवद्भ्यः स्वागतम्। एवमेव अत्र उपस्थितेभ्यः अस्माकं सभा अध्यक्षेभ्यः आचार्य नीलकण्ठमहोदयेभ्यः स्वागतं व्याहरामि। एवमेव अत्र उपस्थितेभ्यः सर्वेभ्यः संस्कृत अनुरागिभ्यः विद्वत्तल्लदेभ्यश्च स्वागतं व्याहरामि। व्याख्यान माట్లాడతారు सर, अनम्यूट करो। यस ओके। व्याख्यानात् पूर्वं सभामुद्दिश्य उद्बोधयितुम् आचार्य के नीलकण्ठमहोदयान् प्रार्थये। हरिः ओम श्रीगुरुभ्यो नमः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। ओम हरिः ओम ओम आप्यायन्तु ममाङ्गानि वाक्प्राणश्चक्षुश्रोत्रम् अथो बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदं माहं ब्रह्म निराकुर्यां मां मा ब्रह्म निराकरोत्। अनिराकरणम् अस्त्वनिराकरणं मेस्तु। तदात्मनि निरतेय उपनिषत्सु धर्माः ते मयि सन्तु। ओम शांति शांति शांतिः। मोदे अहमत्यन्तं पुनः अद्य छान्दोग्योपनिषदः द्वितीयं व्याख्यानं प्रस्तोतुम् अत्र समुपस्थितः अस्माकं मित्रमणिः पेन्ना मधुसूदनः। ह्यः अस्माभिः सम्यक्तया प्रायः तृतीयकाण्डपर्यन्तं श्रुतम्। अद्य चतुर्थ पंचम षष्ठ सप्तम अष्टम एवं एतेषां सर्वेषामपि सारः वयम् इदानीं शृणुमः। तदर्थं पुनः एकवारम् अस्माकं सर्वेषां पक्षतः मधुसूदनम् आह्वयामि। ह्यः अस्माभिः चिन्तितं प्रयोगैः सत्यस्य निरूपणमेव अस्याः उपनिषदः प्रधानांशः इति। अन्यः अपि चिन्तितः अस्माभिः अस्याम् उपनिषदि सत्यकामः, श्वेतकेतुः, उद्दालकः एवञ्च कदाचित् नारदः, सनत्कुमारः एवञ्च इन्द्रस्य विरोचनस्य प्रजापतेः इत्यादीनां प्रसङ्गः वर्तते अस्याम् उपनिषदि इति। सत्यकामस्य कथया वयं किं जानीमः? अभिजात्यात् गुणः एव प्रधानम् इति, जिज्ञासा एव प्रधानम् इति वयं जानीमः, अवगच्छामः। एवञ्च उद्दालकश्वेतकेतोः संवादेन तत्त्वविद्याभ्यासस्य वैशिष्ट्यं ज्ञास्यामः। एवम् अनेके वर्तन्ते। एकमेवाद्वितीयं तदैक्षत बहुभ्यां प्रजायेय इति तत्त्वमसि ह्यः मधुसूदन वदति स्म। एते अत्यन्त किं वदामः, लोके प्रसिद्धानि वाक्यानि अस्याम् उपनिषदि वर्तन्ते। एवञ्च यदा विजानात्यथ सत्यं वदति, अद्य बहुशः मधुसूदनः अस्मान् बोधयिष्यति एतत् मन्त्रं। न विजानन् सत्यं वदति
विजानन्नेव सत्यं वदति विज्ञानं त्वेव विजिज्ञासितव्यम् अतः विज्ञानं भगवो विजिज्ञास इति एतादृशानां मन्त्राणां सारः इदानीम् अद्य वदिष्यति इति मन्ये वयम् इदानीम् अत्यन्तम् उत्सुकाः भवतां व्याख्यानं श्रोतुं मधुसूदन आरम्भं करोतु आगच्छतु धन्योस्मि सर ओम प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु अस्मद्गुरुभ्यो नमः हरिः ओम। अस्य व्याख्यानस्य अध्यक्षाः परमसन्मान्याः अस्माकं ज्येष्ठभ्रातृकल्पाः पादौ नमस्कृत्य ततः अत्र आभासीयपटले विद्यमानान् विदुषश्च प्रणम्य इतरांश्च अभिनन्द्य अहं मम व्याख्यानविषयं प्रस्तोतुं प्रयते। यथा ह्यस्तनव्याख्याने अस्माभिः अधिगतं त्रयो धर्मस्कन्धाः इति। त्रयो धर्मस्कन्धाः इति यज्ञः, अध्ययनं, दानश्च इत्युक्तम्। यज्ञः इति किञ्चित् अहं पीपीटी अपि शेर् करोमि तत् किञ्चित्। तर्हि तत्रोक्तं यज्ञः इति तप एव इति। पुनः अध्ययनं दृश्यते सर? दृश्यते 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 एवमेवं सर। तर्हि तत्र एकनिमेषेण दर्शयिष्यामि। तर्हि ह्यस्तन व्याख्याने केचन विषयाः संस्पृष्टाः, ईषत् स्पृष्टाः, केचन दुस्पृष्टाः, इदानीं सुस्पृष्टाः भविष्यन्ति इति। तर्हि तस्मिन्नेव प्रसङ्गे त्रयो धर्मस्कन्धाः यज्ञः, अध्ययनं, दानमिति। यज्ञः तप एव इति। तत्रापि त्रिविधं तपः भगवद्गीतासु कथितम्। अस्माकं सनातनसम्प्रदाये अस्माकं जीवनं केन नियन्त्रेत इत्युच्यते। तर्हि तत्र यज्ञेन, यज्ञनामकेन तपसा इत्युक्तम्। एतादृशं यज्ञं बहुविधं ब्रह्मणो मुखे विततं बहवः आचरन्ति इति भगवद्गीतासु बोध्यते। अतः तादृशं यज्ञम् अपरिहार्यमिव सर्वे वयम् आचरामः इति उक्तम्। अतः यज्ञस्य प्रथमनिर्देशः, तदनन्तरम् अध्ययनम् इति, ततः पश्चादेव दानम् इति। एकैकस्यापि स्वरूपं तत्र कथितं। तस्मिन्नेव प्रसङ्गे ब्रह्म संस्थो अमृतत्वमेति इति एकवाक्यं श्रूयते। ब्रह्म संस्थः अमृतत्वमेति इति। इदं वाक्यं ब्रह्मणि संस्था, ब्रह्म संस्था, सा यस्य सः ब्रह्म संस्थः सः अमृतत्वमेति, अर्थात् अमृतो भवति, अमृतत्वं प्राप्नोति इत्युक्तम्। विचारितम्। एवं व्याख्यातं यत् अत्र पारिव्राज्यमेव अर्थात् सन्यासाश्रम। तर्हि सन्यासाश्रमे ये भवन्ति प्राप्तसन्यासाश्रमाः त एव ब्रह्मसंस्थायाम् अधिकारिणः इति तु व्यज्यते। अतः प्रश्नो भवति, किम् इतरे अनधिकारिणः? इतरेषाम् अधिकारो अस्ति न वा इति तत्र प्रसङ्गे केचन एवं दर्शयन्ति। सर्वकर्मफलन्यासं सन्यासं कवयो विदुः इति भगवद्गीतोक्तरीत्या सर्वकर्म फलन्यासः। अतः अकर्मण्यता नैष्कर्म्यम् इति द्वयोः महान् भेदः। अत्र पारिव्राज्यम् इति सन्यासे एव, तत्तु द्विः तत्र दर्शितं भाष्ये। अतः तादृश सन्यासिनामेव अत्र अधिकारः इति तु स्पष्टं भगवत्पादीयमतं। परन्तु इतरे तत्र एवं भणन्तः
दृश्यन्ते यत् केवलं सन्यासिनाम् अधिकारः इति न, तर्हि ये चतुर्धाश्रमिणः तेषामेव अधिकारः इति प्रतीयेत। अतः ये तावत् यस्मिन् कस्मिन्नपि आश्रमे भवेयुः तेषां यदि सर्वकर्मफलन्यासः अस्ति अथवा नैष्कर्म्यम् अस्ति ते तावदत्र अधिकारिणः इति वक्तुं शक्यते। अत एव वयं पश्यामश्चेत् अस्माकं नाथसम्प्रदायेपि गृहस्थानामेव अधिकारः। यतः सर्वे सन्यासिनः भवितुं नार्हन्ति, तेन कारणेन गोरखनाथ महाराजाः अपि वदन्ति यत् गृहस्थाश्रमः एतत् कृते अत्यन्त उपयोगी इति। एतत् अस्मिन् प्रसङ्गे भाष्येपि बहुधा कथितं। तदनन्तरं संवर्गविद्या सत्यकाम जाबाली इति तदाख्यानमपि आगच्छति। अस्माभिः संवर्गविद्यायाः सा आख्यायिका श्रुता यत्र रैक्वः एतत् तत्त्वं बोधयति इति। तर्हि जनश्रुतिः इति राजा यदा सपरिवारं रैक्वम् उपसरति ततश्च ब्रह्मविद्याम् अधिजिगीषति तदा रैक्वः तं बोधयति मध्ये कन्यां निधाय एवं हि ब्रह्मविद्या इति। परन्तु ततः किम् अवबुध्यते इत्युक्ते तस्मिन् काले शासकाः अपि तादृशाः योगिनः महान्तः योगिनः आसन्। शासकः इति इदानीं वस्तुतः अत्यन्त निकृष्ट जीवनमित्येव भाव्यते केषाञ्चन चरित्रं त्यक्त्वा। यथा अस्माकं मोदीजी इतरे सन्ति, परन्तु इतरान् पश्यामश्चेत् बहुधा ते पतिताः इति वक्तुं शक्यते, तथा तेषां जीवनं दृश्यते। परन्तु अस्मात् प्रसङ्गात् एतत् बुध्यते यत् तस्मिन् काले जनश्रुति सदृशाः राजानः आसन्, ये तावत् योगबलेन बह्वीः सिद्धिः प्राप्य प्रजाः शासति स्म, तादृशाः राजानः। अत्र योगवासिष्ठेपि तादृशः प्रसङ्गः श्रूयते यत्र राजा स्वयं महान् योगी भवति, अतः योगबलेन सह आकाशचारित्वमपि प्राप्तवान् इति। अत्र तु जनश्रुतिः यथा योगसूत्रे कथ्यते तृतीये पादे शब्दार्थज्ञानविकल्पानाम् इतरेतर अध्यासात् संकरः तत् प्रविभाग संयमात् सर्वभूतऋतज्ञानम् इति एकं सूत्रमस्ति। शब्दार्थ प्रत्ययानाम् इतरेतर अध्यासात् संकरः तत् प्रविभाग संयमात् अपरान्त सर्वभूतऋतज्ञानम् इति। सर्वभूतऋतज्ञानम् इति एका सिद्धिः, तां सिद्धिं प्राप्तवान् अयं राजा जानश्रुतिः इति। परन्तु तस्यापि ज्ञानं पूर्णं नासीत्। अतः पूर्णं ज्ञानम् अधिगन्तुमेव सः रैक्वस्य समीपं गतवान् इति दृश्यते। तादृशी आख्यायिका अस्मान् बोधयति यत् यस्मिन् कस्मिन्नपि वा क्षेत्रे भवतु, परन्तु तत्र सिद्धिम् अधिगन्तुं प्रयासः करणीयः। सिद्धिः इति उपासनाधीना, उपासना इति निरन्तरम् एकविषयकं चिन्तनं। निरन्तरम् इति शब्देन सजातीय प्रत्यय प्रवाहः, विजातीय प्रत्यय अनन्तरितः इति उभयमपि ग्रहीतुं शक्यं। तादृश एकतानता तादृशी भवति चेत् उपासना तैलधारावत् अविच्छिन्न प्रवाहः। अतः तथा आजीवनं यां कञ्चित् विद्याम् उपास्ते सा विद्या तस्य कृते फलवती भवति इति। एतत् बहुधा अस्माकं प्राचीनसम्प्रदाये तत्र तत्र दर्शितम्। इदानीं तृतीय अध्याये यदा वयं मुख्यतया पश्यामः एतद् स्पष्टं दृश्यते, मधुविद्या अग्निविद्या इति। भवतां पुरस्तात् इदानीं दर्श्यते अग्निविद्या, परन्तु मधुविद्या अपि भवति। असौ वा आदित्यो देवमधु तस्य द्यौरेव तिरश्चीन वंशोऽन्तरिक्षम् अपूपो मरीचयः पुत्राः इति एकः मन्त्रः, यत्र असौ
आदित्यः देवमधु इति मधुविद्या। मधु इति शब्दः निरुक्तानुसारं धम इति धातोः व्युत्पन्नः। धम इति पूरणम्। अतः विविध कुसुमेभ्यः समाहृत्य मधु पूरयति मधुमक्षिका। यः साररूपेण संगृह्यते तत् मधु इति वयं जानीमः। तत् कीदृशं भवति? विभिन्नेभ्यः कुसुमेभ्यः आहृत्य एकत्र पूरयति, परन्तु एतावत् एकरूपता भवति यत् अनेकेषामपि एकस्मिन् मधुनि एकरूपता। एतादृशी एकरूपता यत् तत्र पृथक् कर्तुं न पार्यते, तादृशी एकरूपता। यतः तन् मधु संगृह्य यदि कश्चन प्रयतेत यत् एतस्मान् मधोः अहम् एतस्मान् मधुनः अहम् एतस्य कुसुमस्य मधु पृथक् करिष्यामि इति चिन्तयति चेत् तथा न शक्यते, यतः तत् एकरूपं जातं। तथा अत्र विविधात्मके वैविध्यपूर्णे अस्मिन् जगति एकं किञ्चन पूर्णरूपेण तिष्ठति, तन्मधु। तत् आदित्यरूपेण, यतः आदित्यो वा देवमधु इति प्रथममुक्तं खलु। पुनः आदित्यः देवतानां मधु अर्थात् देवतानां सारः। सः स्वरश्मिद्वारा सर्वत्रापि व्याप्नोति इति। तस्य रश्मयः सर्वदिक्षु प्रसरन्ति। अतः तस्य ये प्राञ्चो रश्मयः ता एव अस्य प्राच्यः मधुनाड्यः। आदित्यः देवमधु, तर्हि तस्य नाड्यः तस्य रश्मयः एव। तद्वारा सः आदित्यः सर्वानपि लोकविशेषान् प्रुणाति इत्युक्तं। तर्हि कथमित्युक्ते अस्माकं कृष्णयजुर्वेदेपि एवमुच्यते, उद्यन्तमस्तम्यन्तम् आदित्यम् अभिध्यायन् कुर्वन् ब्राह्मणो विद्वान् सकलं भद्रमश्नुते आसावादित्यो ब्रह्म इति। अतः आदित्यः ब्रह्मा इति तत्रापि कथितम्। अत्र स एव आदित्यः मधुरूपेण अत्र वर्णितः इति वयं स्वीकुर्मः। पुनः तस्य प्राच्याः रश्मयः, दक्षिणाः रश्मयः, उत्तराः रश्मयः इति तस्य संपूर्ण स्वरूपम् अग्रे अस्मिन्नेव तृतीये खण्डे सम्यक् बोधितं, तृतीये अध्याये विभिन्नेषु खण्डेषु। तदनन्तरम् एतत् अमृतम् इति अस्माभिः ज्ञातव्यमिति। तद् यद् आदित्यरूपेण सर्वत्र व्याप्तं तत् अमृतम् इति। अर्थात् तस्य मरणं नास्ति, तत् सर्वत्र सर्वदा सर्वकालेषु भवति इति। अतः अत्रैव उदयश्च नाम सवितुः तन्निवासिनां प्राणिनां चक्षुर्गोचर आपत्तिः तत् अत्ययश्च अस्तमनं न परमार्थतः उदयास्तमये स्तः इति शङ्करभगवत्पादाः कति न्यूनातिन्यूनम् 1500 प्राक् कथितवन्तः। किमिति? सूर्यस्य उदयास्तमयौ न स्तः इति। सूर्यस्य उदयोपि नास्ति, अस्तमयोपि नास्ति। इदानीम् एते वदन्ति आधुनिकाः यत् सूर्यः केवलम् अस्मिन् परस्मिन् भागे भवति चेत् एकस्मिन् भागे दिवा अपरस्मिन् भागे निशा इति। परन्तु एतत्तु उपनिषत्सु एव कथितम् इति एतत् सम्यक् एतस्मात् उपनिषद् भागात् दृश्यते। एतद् अमृतं यदस्ति तदेव आदित्यरूपेण मधुरूपेण तिष्ठति, तद् ब्रह्मा इत्युक्ता। तद् गायत्रीरूपेण उपासनीयम् इत्यपि अग्रे बोध्यते। गायत्री वा इदगं सर्वं भूतं यदिदं किञ्च वाग्वै गायत्री इति। वस्तुतः छान्दोग्योपनिषदि गायत्री स्वरूप निरूपण प्रसंगे एतदुक्तं यत् गया वै प्राणाः प्रोक्ताः तान् त्रत इति गायत्री। अर्थात् प्राणाः गयाः, प्राणानां त्राणं करोति, गयानां त्राणं करोति इति गायत्री इति एकं स्वरूपमुक्तम्।
तस्याः गायत्र्याः हृदयेन सह अभिसम्बन्धः इत्यपि तत्र निरूपितं। ततः साक्षात् आदित्यरूपस्य सूर्यस्य अस्माकं हृदयेन सह सम्बन्धः, साक्षात् सूर्यस्य आदित्यरूपस्य किरणाः अस्माकं हृदयेन सह सम्बद्धाः इति एवं तत्रैव दर्शितम्। अतः एतद् गायत्री स्वरूपं तत्रापि तदेव कथं आदित्यरूपेण, पृथ्वीरूपेण, वायुरूपेण भवति, सा कथं चतुष्पदा अस्ति इति बोधयित्वा तावानस्य महिमा ततो ज्यायागुंश्च पूरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्य अमृतं दिवि इति अन्यत्रापि कृष्णयजुर्वेदे वर्तते। सः एतावान् भाग एव एतावानस्य महिमा इति, अर्थात् सर्वत्र व्याप्तस्य ईश्वरीय तत्त्वस्य महिमा महत्त्वम् एतावदस्ति यत् एतावानस्य महिमा अतो ज्यायागुंश्च पूरुषः किं पादोऽस्य विश्वा भूतानि, विश्वानि भूतानि अर्थात् सर्व भुवनानि सर्व प्राणिनः एतत् सर्वं पादः इति, अर्थात् केवलं चतुर्थः भागः। पादत्रयमस्ति, यतः चतुर्षु पादेषु चतुर्थः पाद एव एतावत् सर्वं विश्वं, परन्तु यत् भागत्रयात्मक भागो अस्ति, भागत्रयात्मकः अवशिष्टः, तत्र किमस्ति इत्युक्ते त्रिपादस्य अमृतं दिवि इत्युक्तं। तद् वस्तुतः अमृतं, तत् द्युलोके वर्तते, अर्थात् प्रकाशमय अमर अमृत स्वरूपात्मके तस्मिन् लोके अस्ति इति। यद्वै तद् ब्रह्म इतीदं वावतद्योऽयं बहिर्धा इति, एतत् वस्तुतः पुरुषस्वरूपं त्रिपाद अमृतस्वरूपम् इति एतद् अस्मिन्नेव खण्डे बोध्यते। पुनः अत्र भाष्यम् अस्ति भगवत्पादानां, परन्तु वयम् अग्रे यदा गच्छामः मुख्यतया चतुर्दश खण्डे शाण्डिल्य विद्या इति एका विद्या आगच्छति। शाण्डिल्य विद्या वस्तुतः वैदिकसम्प्रदाये शाण्डिल्यमहर्षीणां महत्त्वं वरीवर्ति, यतः शाण्डिल्यमहर्षयः प्रभाविनः केचन महर्षयः, यतः तेषां शाण्डिल्य भक्तिसूत्रमपि विद्यते। वैदिकसम्प्रदाये बहुधा तेषां नाम श्रूयते। तादृशाः इमे शाण्डिल्यमहर्षयः। ते तन्नाम्ना काचन विद्या, तत्र प्रथमं तावत् वाक्यं यत् उपात्तं सर्वं खल्विदं ब्रह्मा तज्जलानिति उपासीत इति। इदमिति इदमानिर्दिश्यमानं सर्वमपि नामरूपात्मकं जगत्। यथा जन्माद्यस्य यतः इति अतः एतत् शब्देन यथा बोध्यते, तथा अत्रापि इदम् इति इदमा यस्य निर्देशो भवति तद् वस्तुतः सम्पूर्णमपि नामरूपात्मकं जगत्। परन्तु एतत् जगत् सर्वं खलु इदम् इति तदुद्दिश्य ब्रह्मा इति विधानम्। अतः उद्देश्य विधेय भाव आकलने एवं स्पष्टं दृश्यते यत् सर्वं खलु इदम् इति उद्दिश्य ब्रह्मा इति विधीयते। तर्हि एतत् ब्रह्म इति बोधनीयं, परन्तु एतत् ब्रह्म पूर्णरूपेण अस्ति चेत् पुनः किमर्थं बोधनीयम्? एतत् वस्तुतः अत्र कोऽपि विधिविशेषो नास्ति। अपूर्वविधिर्वा विनियोगविधिः, प्रयोगविधिः, अधिकारविधिः इति मीमांसाशास्त्रगतः कोऽपि विधिप्रकारः अत्र न दृश्यते। एतत् एकं साधारणं वाक्यमिव, सर्वं खल्विदं ब्रह्म। तर्हि तेन किं बोध्यते, किं कर्तव्यं? यतः अत्र किञ्चित् अस्माभिः चिन्तनीयं यत् तत्त्वसमन्वयात् इति सूत्रस्थ भाष्ये शङ्करभगवत्पादैः एतादृशं चिन्तितं यत् एतादृशानि उपनिषद्वाक्यानि तत्र तत्र उपलभ्यन्ते। एतैः वाक्यैः न कश्चन विधिः बोध्यते। विधिं विना पुरुषः तत्र प्रवृत्तो न भवति। अतः प्रवृत्तिविधायकः वेदभागः खलु। प्रवृत्तिविधायकः
स एव विधिर्विधायकः इति विधिवाक्यम् इति वयं वदामः। विधिर्विधायकः, तर्हि अत्र विधिः क्रिया, विधिः चोदनालक्षणोऽर्थो धर्मः, चोदना इति अपूर्वं, चोदना इति आदेशः अपि, विधिः अपि, तादृशं किमपि नास्ति चेत् एतत् वाक्यं प्रमाणं किम् उत अप्रमाणम् इत्यत्र शङ्करभगवत्पादैः चर्चा कृता, तत्र निष्कर्षः अपि दर्शितः। वस्तुतः यत्र स्वर्गकामो यजेत इति वाक्यं भवति, तर्हि तत्र यः स्वर्गम् इच्छति सः यज्ञं करोतु इति सम्बन्धः, अधिकारविधिः फलविधिः। अतः उभयमपि एकेन वाक्येन बोध्यते। तर्हि सः यः स्वर्गमिच्छति सः यज्ञं करोति, सः यज्ञः कथं करणीयः इति पुनः प्रयोगविधिः, तत्र अङ्गत्वबोधकः विनियोगविधिः इति सर्वम् आगच्छति। परन्तु अत्र तु विधिरेव नास्ति चेत् पुरुषप्रवृत्तिर्न भवेत् इति शङ्कायां जातायां शङ्करभगवत्पादैः उक्तं, विधिच्छायानि वाक्यानि यथा तथा सिद्धवस्तुनिर्देशकवाक्यानि अपि प्रमाणानि। अर्थात् एतानि वाक्यानि सिद्धवस्तुबोधकानि। अतः सिद्धं नाम भगवत्पादाः वदन्ति परिनिष्पन्नं वस्तु। परिनिष्पन्नम् इति तद् वस्तुतः क्रियाजन्यं नास्ति। यदि ब्रह्म क्रियाजन्यं स्यात् तर्हि यथोक्तम् अन्यत्र प्राप्यं वा उत्पाद्यं वा विकार्यं वा संस्कार्यं वा भवेत्। परन्तु तत्र येन केनापि कर्मविशेषेण कश्चन विकारः नायाति ब्रह्मणि इति कारणेन ब्रह्म कर्म न भवति। ब्रह्म कदापि कर्म न भवति। कर्म न भवति चेत् तत्र तत् सिद्धमेव। साध्यं यत्र तत्र कर्म भवति। पचति इत्युक्ते तत्र तादृश विक्लित्यनुकूलव्यापारः अथवा व्यापारवान् कश्चन इति तत्र बोध्यते। परन्तु ब्रह्म इति स्वयं सिद्धं, स्वयं परिनिष्ठितं, स्वयं सर्वं तद् बोधयितुं सर्वं खल्विदं ब्रह्म इति विहितम्। अतः एतादृशप्रसङ्गे स्पष्टमेव अस्माभिः सिद्धवस्तुनिर्देशकवाक्यान्यपि प्रमाणतया स्वीकरणीयानि इति शङ्करभगवत्पादानुसारम् अस्माभिरपि बोद्धव्यम्। इतरे आचार्याः न स्वीकुर्वन्ति। इतरे आचार्यास्तावत् सिद्धवस्तुबोधकं यथा आम्नायस्य क्रियार्थत्वात् आनर्थक्यम् अतदर्थानाम् इति मीमांसाशास्त्रे किञ्चन सूत्रं, तदनुगुणम् आम्नायस्य सर्वस्यापि क्रियार्थत्वम् इत्येव ते वदन्ति। अतः अत्र सर्वं खलु इदं ब्रह्म इत्यत्र कापि क्रिया न बोध्यते। अतः क्रियाबोधकत्वाभावात् अत्र प्रामाण्यं नास्ति इति। परन्तु एतस्य निराकरणं बहुधा कृतम् इति वयं पश्यामः। अतः शाण्डिल्यविद्यायाः आरम्भे एव सर्वं खल्विदं ब्रह्म इत्युक्त्वा तज्जलानिति उपासीत इति पुनः उपासना विहिता। एषा उपासना कीदृशी इत्युक्ते यः विषयः जन्माद्यस्य यतः इति सूत्रेण बोधितः, अस्य अर्थात् अस्य अस्माकं ज्ञानविषयस्य जगतः जन्म आदि जन्मस्थितिसंहाराः यतः इति कारणनिर्देशः इति वदन्ति पञ्चमी। तर्हि यस्मात् तद् ब्रह्म इति निर्देशः। स एव आशयः अत्रापि तज्जलानिति उपासीत। अर्थात् तज्ज इति जन्म, ल इति लयः, अनि इति स्थितिः। अतः जन्मस्थितिभङ्गाः यतः भवन्ति तद् ब्रह्म इति ब्रह्मसूत्रे यत् संगृह्य दर्शितं तदत्र मूलसूत्ररूपेण मूलवाक्यरूपेण दर्शितम् उपासनाप्रकारः यत् एतत् सर्वमपि यस्मादुद्भवति, यस्मिन् सम्भवति, यस्मिंश्च लीयते तत् ब्रह्म इति। एतदेकं तज्जलानिति उपासीत इत्येतादृशं वाक्यम् उपादाय नैयायिकेरपि उपासना दर्शिता। यथा उदयनाचार्याः न्यायकुसुमाञ्जलिग्रन्थस्य पञ्चमे स्तबके एवं लिखन्ति, कार्यायोजनधृत्यादेः पदात् प्रत्ययतः श्रुतेः वाक्यात् संख्याविशेषाच्च साध्यो
विश्वविद अव्ययः। विश्ववित् इति सर्वज्ञता, अव्ययः इति नित्य स्वरूपं नित्यता। एवं विश्वविद अव्ययः अर्थात् नित्यः सर्वज्ञः ईश्वरः एकः साधनीयः इति तत्र दर्शितं। परन्तु कथं साधनीयः? अनुमानप्रमाणेन। हेतवः के इत्युक्ते कार्य आयोजन धृति एवं क्रमेण दर्शितं। तत्र कार्यम् इति यत् स्वीकृतं क्षित्यङ्कुरादिकं सकर्तृकं कार्यत्वात् घटवदिति अनुमानप्रयोगः। अत्रापि एवं दर्शयन्ति यत् तत् जलानिति उपासीत, अर्थात् एतस्य सर्वस्यापि जगतः मूलकारणं स्थितिकारणं लयकारणं यत् तद् ब्रह्म इति ब्रह्मनिर्देशः अत्र, अन्यत्र केवलम् ईश्वरनिर्देशः इति वयं पश्यामः। एवं यस्माच्च सर्वमिदं ब्रह्म, अर्थात् यतः एतत् सर्वमिदं ब्रह्म, अतः किं करणीयं? शान्तः अर्थात् रागद्वेषादि रहितः सः उपासीत। तर्हि निरन्तरतया एतत् सर्वमपि जगत् ब्रह्म, एतस्य कारणं सर्वविधमपि कारणं ब्रह्म इति उपासना करणीया इति। अतएव अथ खलु क्रतुमयः पुरुषो यथा क्रतुरस्मिन् लोके पुरुषो भवति तथा इतः प्रेत्य भवति स क्रतुं कुर्वीत इत्यपि मन्त्रः शाण्डिल्यविद्यायां श्रूयते। क्रतुः इति साधारणतया कर्म इति स्वीकुर्वन्ति, भाष्यानुसारं तावत् क्रतुरिति सङ्कल्पः। अतः यथा क्रतुरयं पुरुषः इत्युक्ते वयं सर्वे पुरुषाः, वयं सर्वे स्त्रियः अपि। वस्तुतः वयं यथा क्रतुरयं पुरुषः इत्युक्ते अस्माकं यः सङ्कल्पः यादृशो वा भवति वयं तथा भवामः। अतः क्रतुं कुर्वीत अर्थात् उत्तमं सङ्कल्पं कुर्वीत इति अत्र निर्देशः। भगवद्गीतास्वपि श्रद्धामयो हि पुरुषः यो यच्छ्रद्ध स एव सः, यो यच्छ्रद्धः स एव सः इत्युक्तम्। श्रद्धा नाम भाष्यानुसारम् आस्तिक्य बुद्धिः। अतः यः अस्ति इति हृदयेन गृह्णाति तस्मिन् श्रद्धा अस्ति, सः श्रद्धावान्। अतः यथा सः श्रद्धां करोति तथा संकल्पं कृत्वा अग्रे कर्म करोति, उपासना कर्मरूपेणैव स्वीकृता, तथा सः भवति इत्युक्त्वा अयं यः संकल्पं करोति जीवः सः किं स्वरूपः इति जिज्ञासायाम् अत्रोच्यते मनोमयः प्राणशरीरः भारूपः सत्यसंकल्पः आकाशात्मा सर्वकर्मा सर्वकामः सर्वगन्धः सर्वरसः सर्वमिदम् अभ्यात्तो अवाकी अनादरः। वस्तुतः एतत् आत्मस्वरूपम्। तर्हि शरीरे अत्यंत परिच्छिन्न स्वरूपेण वर्तमानोऽपि आत्मा एवं स्वरूपः इति शाण्डिल्यविद्यायां बोध्यते। इदं वाक्यम् अन्यत्रापि बहुत्र तत्तत् प्रसंगे भाष्यकारैः स्वीकृतं चर्चितम्। अत्रैव समस्या भवति यत् आत्मा सगुणो वा निर्गुणः, ब्रह्म सगुणमुत निर्गुणम्, अत्रैव समस्या। यतः अस्मिन् वाक्ये एवं स्पष्टं दृश्यते मनोमयः प्राणशरीरः भारूपः सत्यसंकल्पः इति एतत् सर्वं स्वीकृत्य सर्वगुणात्मकं ब्रह्म इति वक्तुं शक्यते। परन्तु शङ्कराचार्याः कथयन्ति एतत् सर्वं गुणरूपेण न स्वीकर्तव्यम्। गुणाः इति रूपरसादि भवन्ति अथवा सत्वरजस्तमांसि भवन्ति, परन्तु एतत् सर्वं गुणरूपेण न, एतत् सर्वं स्वरूपमेव इति अपरे गुणरूपेण स्वीकुर्वन्ति। परन्तु सः आत्मा यः मनोमयः भारूपः सत्यसंकल्पः अवाकी अनादरः इति सः आत्मा अस्माकं हृदये आत्मा अन्तर्हृदये अत्यंत सूक्ष्मरूपेण तिष्ठति। अयं सिद्धान्तः भगवद्गीतासु दृश्यते, ब्रह्मसूत्रेषु दृश्यते यत् ईश्वरस्य अस्तित्वं कुत्र इत्युक्ते अस्मासु
सर्वेष्वपि हृदयभागे इति स्पष्टम् उक्तम्। एवं शाण्डिल्यविद्या अग्रे प्रवर्तते। एषम आत्मा अन्तर्हृदयः इत्युक्त्वा पुनः अग्रे प्रेत्य अभिसम्भवितास्मि इत्यपि तत्र वाक्ये लभ्यते। अतः मरणानन्तरं यः उपासकः सः मरणानन्तरं तदेव प्राप्नोति। अर्थात् आजीवनं यस्य उपासनां कृतवान् सः तत्र प्राप्नोति इति। अत्र ताडेपल्ली वीरराघवशास्त्रिणः अस्माकं महत् प्रमाणं। यतः तेषां जीवने वयम् अवलोकितवन्तः यत् आजीवनं बाला त्रिपुरसुन्दरी उपासना तैः कृता। अतः तेषां यदा शरीरत्यागो जातः, यदा अग्निसात् कृतं शरीरं, तदा तस्मात् अग्नेरेव काचन स्त्रीमूर्तिरुद्भूता इति इंटरनेट् मध्येपि लभ्यते तत् चित्रम्। अर्थात् आजीवनं यस्य उपासना विहिता सा विद्या तत्र मूर्तिभूता अवलोकिता बहुभिरिति फोटो अपि स्वीकरोति। तर्हि एतद् वस्तुतः अस्माभिः निराकर्तुं न शक्यते। यतः विद्या उपासना इति अस्माकमेव स्वरूपं। तेन कारणेन अस्माकं सनातनसम्प्रदाये विद्यायाः अर्थात् उपासनायाः महत्त्वम् अधिकतया वर्वर्ति इति वयम् एतस्मात् प्रसङ्गात् जानीमः। एवं कस्य कीदृशम् उपासनम् इत्यत्र पूर्वमपि अस्माभिः दृष्टं यत् वाक्, प्राणः, मनः, आकाशः, आदित्यः इति एतत् सर्वं ब्रह्म इत्युपासीत इति। पुनः तद् ब्रह्म चतुष्पात् इति। तत्र माण्डूक्योपनिषद्यपि तद् ओङ्कारस्य चतुष्पात्वं यथा दर्शितम्, अत्रापि एकैकस्य चतुष्पात्वम् अर्थात् ब्रह्मणः एव चतुष्पात्वं दर्शितं। तदनन्तरं पुनः एतत् रैक्वप्रसङ्गोऽपि भवति। अग्रे अयम् एकः प्रसङ्गः पञ्च अग्नयः। तत्र द्यौः इति एकः अग्निः, पर्जन्यः इति मेघः अथवा वायुः। अग्निः इति अस्माकं ब्राह्मणग्रन्थानुसारं यदग्रे अभवत् तद् अग्रिरभवत् इति। अग्रे अर्थात् सर्वेषां सृष्टेः प्राक् यः आसीत् अग्रे आसीत्, अतः प्राक्काले अग्रिः इत्युक्तवन्तः इति। परोक्षप्रिया इव हि देवाः पारोक्षमिच्छन्ति इति कारणेन अग्रि इति अनुक्त्वा अग्नि इत्युक्तवन्तः। रकारस्य स्थाने नकारं कृतवन्तः। अतः अत्र यदा पञ्चाग्नि रूपेण एतस्य वर्णनं कृतं, अत्र सर्वत्रापि अस्माभिः द्रष्टव्यम् एतत् मूलं तत्त्वं। तत्र द्युलोकः, पर्जन्यः, पृथिवी, पुरुषः, स्त्री इति। अतएव प्रथमं तावत् द्यौः अर्थात् द्युलोकात् पर्जन्यपर्यन्तम् आगच्छति सृष्टिमूलं। ततः पृथिवीं प्रविशति, पृथ्वीतः शाकपाकादिद्वारा पुरुषस्य शरीरं प्रविशति। ततः रेतस्सेकद्वारा अर्थात् यदा पुरुषः रेतः सिञ्चति तद्वारा स्त्रीशरीरं प्रविशति। ततः शरीरं धृत्वा बहिरागच्छति। एवं कश्चन क्रमः। सः क्रमः अन्यत्रापि दर्शितम्। अहं दर्शितः यथा अहम् अग्रे दर्शयिष्यामि। तर्हि एवं पञ्च अग्निस्वरूपमपि पुनः आगमिष्यति। पञ्चाग्निस्वरूपमपि उपनिषत्सु अर्थात् छान्दोग्योपनिषदः पञ्चमे अध्याये स्पष्टं दर्श्यते। पुनः आकाशस्य सर्वभूतमूलस्वरूपमपि दर्शयन्ति। यथा सर्वेषामपि मूलं किमिति प्रश्ने आकाशः इत्युक्तम्। आकाशाध्येव खल्विमानि भूतानि जायन्ते जातानि जीवन्ति तत् अभिसंविशन्ति प्रविशन्ति अभिसंविशन्ति इति। तथा अस्माकं तैत्तिरीय उपनिषद्यपि वर्तते। अतः अयम् आकाशः, केचन वदन्ति इदम् आकाशं, चिन्ता नास्ति। यतः शब्दगुणकम् आकाशम् इति तर्कसङ्ग्रहे आत्मनः आकाशः सम्भूतः इति पुल्लिङ्गनिर्देशोऽपि दृश्यते, उभयदापि अस्ति। तर्हि आकाशः
ब्रह्म सर्वमूलकारणरूपेण। अतः एतत् परमाकाशरूपेण स्वीकरणीयं, भूताकाशरूपेण न स्वीकरणीयमिति अस्य चर्चा इव ब्रह्मसूत्रेषु लभ्यते। पुनः एवम् उपासना अत्र दृश्यते। हिंकारः, प्रस्तावः, उद्गीतः, प्रतिहारः, निधानम्। वस्तुतः एवं पञ्च दृश्यन्ते सामविशेषाः। छान्दोग्योपनिषदिति सामवेदस्य उपनिषत्। तर्हि एते पञ्च सामप्रकाराः वा? तर्हि तत्र एतेषां सर्वेषामपि पञ्चानां प्रतीकात्मकत्वं दर्शितं। यतः हिंकारः इत्युक्ते वायुरेव, प्रस्तावः इत्यत्र पर्जन्यः, उद्गीतः इत्यत्र वृष्टिः, प्रतिहारः अर्थात् प्रतिहार इति विद्युत्, पुनः स्फूर्च्छदुः इति वज्रः, एतद्द्वयमपि। निधानम् इति यदा वृष्टिः समाप्ता पुनः मेघाः। एवं पञ्च स्थलेषु बहिः भौतिकदृष्ट्या एते पञ्च दृश्यन्ते इति छान्दोग्योपनिषदि दर्शितम्। एकः मुख्यविषयः यत् बहूनामपि अत्र जिज्ञासा भवति, यत् साधारणजनाः अपि अत्रैव पृथिव्याः तले निवसन्ति। साधारणजनाः, प्राकृताः, उपासकाः अपि अत्रैव सन्ति, सिद्धपुरुषाः अपि अत्रैव सन्ति, ब्रह्मज्ञानिनः अपि अत्रैव भवन्ति। तर्हि सर्वेषां गतिः का इति जिज्ञासायां देवयान पितृयान द्वयस्यापि विवरणं लभ्यते छान्दोग्योपनिषदि। अत्र देवयानमार्गेण उपासकाः कथं गच्छन्ति? आदौ तावत् अधस्ताद् वयं पश्यामः। आदौ सूर्यरश्मीन् प्रविशन्ति, सूर्यरश्मिद्वारा दिवसं गच्छन्ति, दिवसात् ते शुक्लपक्षं प्रविशन्ति, शुक्लपक्षात् उत्तरायणम्, उत्तरायणात् सूर्यं, ततः चन्द्रं, ततः विद्युतं, ततः अमानवीयं पुरुषम् इति अयं क्रमः। एवं तावत्पर्यन्तं गच्छन्ति इति। सः अमानवः पुरुषः तान् ब्रह्म नयति इत्यपि वाक्यं लभ्यते छान्दोग्योपनिषदि। एवम् अयम् उत्तरायणक्रमः। पुनः अपरत्रापि पितृयानक्रमः अस्ति। अत्र धूमः, रात्रिः, कृष्णपक्षः, दक्षिणायनं, पुनः पितृमार्गः, ततः आकाशः, ततः चन्द्रः, ततः भूतानि, एवं गच्छति सः। पुनः सः भूतानां सः देवानाम् आहारो भवति इति एवं दर्शितम्। अर्थात् सः पुनः पुनः एतां पृथिवीम् आगच्छति, पुनः सः जन्म प्राप्नोति इति। अतः ये देवयान अर्थात् अनेन मार्गेण गच्छन्ति देवयान इति, तेन मार्गेण गच्छताम् अनावृत्तिः, पितृयानेन गच्छताम् आवृत्तिः इति एतदपि दर्शितम्। प्रत्यागमनक्रमः कः इत्युक्ते सः क्षीणे पुण्ये मर्त्यलोकं तु विशन्ति, परन्तु कथं विशन्ति इत्युक्ते आदौ तावत् ते मेघान् प्रविशन्ति, तत्रापि आदौ मेघान्, तदनन्तरं जलदान्, ततः अर्थात् अभ्रं, ततः आकाशम् आगच्छन्ति, आकाशात् जलद्वारा पृथिवीम् आगच्छन्ति, पृथिवीं प्रविश्य ते शाकादिषु गच्छन्ति, सः जीवः गच्छति इति। ततः यदा वयम् अर्थात् स्त्रीपुरुषादिकाः सर्वे यदा शाकादिकस्य ग्रहणं कुर्वन्ति, तद्वारा शरीरे रसधातुरूपेण परिणमति इति। सः अन्तः गत्वा पुनः तत्र शुक्रशोणितरूपेण परिणतिं प्राप्नोति। ततः पुनः अग्रे प्रक्रियाद्वारा, सृष्टिप्रक्रियाद्वारा सः अग्रे गच्छति इति। तर्हि अयं क्रमः आकाशात् वायुः, ततः अभ्रं, ततः जलदं, ततः वृष्टिं, ततः शाकादिकम् इति, ओषधीः इति। अतः एव ओषधीषु जीवतत्त्वम् अस्ति इति
वयं दृढं विश्वसिमः आहारशुद्धौ सत्त्वशुद्धिः सत्त्वशुद्धौ ध्रुवा स्मृतिः इति एतदर्थमेव यत् यदि वयं योग्यम् आहारं स्वीकुर्मः ततः यत् जीवतत्त्वम् अस्मान् प्रविशेत् तद् योग्यमेव प्रविशेत् इति तदर्थमेव शुद्धिः काचन कथिता। एवं अग्रे गत्वा उद्दालक आरुणि श्वेतकेतु आरुणेय इति कश्चन संवादः अपि दृश्यते। यथा वयम् एतं प्रसङ्गं जानीमः यत् बालकः आचार्यं गत्वा एवं पृच्छति यत् मम अध्ययनं तु जातं परन्तु तद् अध्ययनं पूर्णमिव मम भाति। तदा पिता वदति वस्तुतः ब्रह्मबन्धुरिव असि, द्रष्टुं सर्वं ज्ञातमिव दृश्यते परन्तु तथा नास्ति। उत तम् आदेशम् अप्राक्षः येन अमतं मतं भवति अविज्ञातं विज्ञातं भवति अश्रुतं श्रुतं भवति इति तत्र संवादे आगच्छति। यत् वस्तुतः यत् ज्ञातव्यं तद् विहाय सर्वं ज्ञातम् इति भाति। अतः तद् ज्ञातं यस्मिन् ज्ञाते सर्वमिदं विज्ञातं भवति इति तद् ज्ञातं किम्? तर्हि तत्र बालकः वदति न, अहं सम्यक् न ज्ञातवान् इति। यतः आचार्यापि मां नावोचन् इति वदति। तर्हि पिता तस्मिन् प्रसङ्गे एवं दर्शयति यथा न्यग्रोधबीजम् आनीय तद् भङ्क्त्वा तत्र अन्तः पश्यतु। अन्तः यदा पश्यति तत्र वस्तुतः कणाः लभ्यन्ते, परन्तु पिता वदति एतद् ब्रह्म, एतदेव अग्रे अग्रे अनेकरूपेण परिणमति इति। अतः एतद् ब्रह्म। पुनः जले लवणं संस्थाप्य पृच्छति एतस्मात् जलात् लवणं पृथक् करोतु इति। परन्तु बालकः वदति कर्तुं न शक्यते। तथा सर्वस्मिन्नपि एकीभूय तिष्ठत् तत्त्वमेव ब्रह्म इत्यपि दर्शयति। तर्हि सर्वत्रापि एतादृशैः उदाहरणैः सम्यक् एवं बोधयति यत् ब्रह्म इति सर्वं खल्विदं ब्रह्म इत्यस्यैव अत्र विस्तारः। एतत् सर्वमपि तद् विस्ताररूपेण तद् व्याख्यानरूपेणैव लभ्यते इति। अतः एकं मृतं प्रति नीत्वा इदानीं आह्वयतम् इत्युक्ते आह्वाने कृतेपि सः नोत्तिष्ठति। तर्हि इदानीं नामरूपं कस्य? रूपं तावत् शरीरस्य, यस्य नाम इति पूर्वमासीत् सः तावत् अत्र नास्ति इदानीं। तर्हि कुत्र गतः? सः कः इत्युक्त्वा सः एव वस्तुतः आत्मा, शरीरं तावत् नश्वरम् इति तस्मिन् प्रसङ्गे बोधयति। एतदेव इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते। एतद् यो वेत्ति तं प्राहुः क्षेत्रज्ञमिति तद्विदः। अतः एतद्द्वयमपि आवश्यकम् इति क्षेत्ररूपेण जगत् क्षेत्रज्ञरूपेण आत्मानं तत्र बोधयति। इदं क्षेत्रं यच्च यादृक्च यद्विकारी यतश्च स च यत्प्रभावश्च। एतत् सर्वमपि भगवद्गीतासु 13 अध्याये कथितं। तदपि आगच्छति। पुनः अस्मिन्नेव श्वेतकेतु प्रसङ्गे एवं विविधैः दृष्टान्तैः तत्त्वं बोधयित्वा नवधा नववारं पिता वदति तत्त्वमसि श्वेतकेतो। अयं विषयः अस्माभिः ह्यः चर्चितः। तत्त्वम् असि अर्थात् आत्मानं परिच्छिन्नरूपेण यः पश्यति सः वस्तुतः अपरिच्छिन्न ब्रह्मरूपः इति अयमेव अद्वैतसिद्धान्तः अत्र बोधितः। तर्हि वयं सर्वे ब्रह्मस्वरूपाः। अरे तर्हि मम सुखदुःखादिकं सर्वमस्ति, तर्हि ब्रह्मणापि सुखदुःखादिकम् अस्ति किम्? तर्हि एते वदन्ति न। किमर्थं? तस्य सुखदुःखे न स्तः। सुखदुःखादिकं यावत्पर्यन्तं जीवदशा, यावत्पर्यन्तम् अन्तःकरणावच्छिन्नत्वं तावत्पर्यन्तम् इत्येव शङ्करभगवत्पादानां सिद्धान्तः। अतः यस्य ब्रह्मणः अन्तःकरणं नास्ति तस्य कथं वा सुखदुःखादिकं भवेत्? यः सत्यसङ्कल्पः पूर्णसङ्कल्पः तस्य
कस्य अभाववशात् दुःखं भवेत्, कस्य हानेः तस्य शोको भवेत्। अतः तत्र को मोहः, कः शोकः, एकत्वम् अनुपश्यतः इति अस्माकं दृष्ट्या यद् एकत्वं तदेव ब्रह्म, तर्हि तत्र कथं वा द्वैतजातं सुखदुःखादिकं भवेत् इति तत्र बहु स्पष्टं दर्शितं। पुनः एतद् मया दर्शितं कथं क्रमेण एतावत्पर्यन्तम् आगच्छति जीवः। नाम, पुनः वाक्, पुनः मनः, ततः बुद्धिः, ततः चित्तं, ततः ध्यानं, ततः ज्ञानं, ततः शक्तिः, वीर्यं, ततः जलम्, अग्निः, आकाशः, स्मृतिः, अपेक्षा, आकांक्षा, पुनः जीवसारः इति। एवं वस्तुतः नाम इत्यारभ्य एतावत्पर्यन्तं तस्य विलासः, तस्य अभिव्यक्तिः जाता। इतः आरभ्य नाम, अतएव तस्य नाम महद्यशः इति उपनिषत्सु गीयते यत् परमेश्वरस्य नाम तावन्मात्रमेव तस्य महत् यशः। तादृश परमेश्वरात् क्रमेण एतत् सर्वं विनिष्पन्नम् इत्यपि दृष्टं। पुनः आत्मा इति सर्वत्र आत्मा, तत् पुरतः, पृष्ठतः, उत्तरतः, दक्षिणतः, अधस्तात्, बहिः, अन्तः, तत् आत्मतत्त्वमेव इति दर्शयितुं। तर्हि पूर्वमुक्तं सर्वं खलु इदं ब्रह्म इति, इदानीम् आत्मा इति वदति। तर्हि शङ्करभगवत्पादाः तत्र कथयन्ति आत्मा च ब्रह्म इति। आत्मैव च इति एव अर्थे। तर्हि आत्मा च इत्युक्ते आत्मैव ब्रह्म। कथं? सर्व उपाधि विनिर्मुक्तं चैतन्यरूपम् आत्मैव ब्रह्म इति, तदपि आत्मस्वरूपं तत्र जोघुष्टम् इति वयं पश्यामः। एवं क्रमेण अस्माकं मनुष्यजीवने आवश्यकम् उपासनादिकं दर्शितं। पुनः कथं सः शरीरं विहाय गच्छति, कुत्र गच्छति, पुनः कथं प्रत्यागच्छति इति सर्वमपि अस्याम् उपनिषदि स्पष्टतया भणितं। वस्तुतः कठोपनिषदि नचिकेतसः ये प्रश्नाः आसन्, अर्थात् सांपरायिकविषयगत प्रश्नाः, ते सर्वेपि अत्र समाहिताः इति भाति। अतएव एतस्याः उपनिषदः एकं मूलभूतं वाक्यं नाम एकमेवाद्वितीयं ब्रह्म इति। एकम् एव अद्वितीयं। तर्हि कश्चन प्रश्नं कृतवान् विद्यारण्यस्वामिनां पुरतः, अरे अद्वितीयमिति एकमेव, एकमपि, एव इत्यपि, अद्वितीयमित्यपि, तर्हि शब्दत्रयेण एकमेव बोध्यते खलु, तर्हि शब्दद्वयं व्यर्थं। तर्हि तैः एवमुक्तम् एकम् एव अद्वितीयम् इति शब्दत्रयेण सजातीयभेदरहितं, विजातीयभेदरहितं, स्वगतभेदरहितं एकं ब्रह्म इति बोधयितुम् इष्टम्। अतः एतद् व्यर्थं नास्ति, सर्वस्यापि विशेषणस्य तत्र महत्त्वम् अस्ति इति। अतः एकमिति सजातीयभेदरहितम्, एव विजातीयभेदरहितम्, अद्वितीयं स्वगतभेदरहितं। परन्तु इतरे तादृशं न स्वीकुर्वन्ति। एकमेव अद्वितीयम् इत्यत्र अद्वितीयशब्दस्य अद्वितीयः अस्ति चोळसम्राट् भूतले इति वाक्यं स्वीकृत्य विशिष्टाद्वैती वर्तते यत् अद्वितीयोऽस्ति चोळसम्राट् इत्युक्ते तादृशः अपरः नास्ति इत्येव, परन्तु तद् विजातीयः भवितुम् अर्हन्ति। तथा अद्वितीयं ब्रह्म इत्युक्ते ब्रह्म सदृशं तत्त्वान्तरं नास्ति, परन्तु ब्रह्म विसदृशं जगदस्ति, जीवः अस्ति इति ते तृत्ववादिनः चिदचित् ईश्वररूपेण तृत्वं स्वीकुर्वन्ति इति। वस्तुतः अग्रे एतादृशस्य महतः वेदान्तविशेषस्य आविर्भावस्य मूलं वयम् अत्र पश्यामः, एकमेव अद्वितीयं ब्रह्म। पुनः तत्रैव अपरत्र पञ्चीकरणं भवति चेदपि अस्याम् उपनिषदि अस्मिन् प्रसङ्गे सद्विद्या प्रसङ्गे त्रिवृत्करणवादः आगतः।
त्रिवृत्करणेन पञ्चीकरणमपि अस्माभिः बोद्धव्यमिति दर्शितम्। एतद् महतः सिद्धान्तस्य मूलं। तद् अग्रे गत्वा 6 अध्याये एव सतो मूलमन्विच्छ सत इमाः प्रजाः प्रजायन्ते सन्मूलाः सत्प्रतिष्ठाः सदायतनाः इति बहु सुन्दरं। यत् बीइंग एंड बिकमिंग इति पाश्चात्यदर्शने वदन्ति, तर्हि बीइंग इति सत्, तत् कथं, तस्य स्वकीयं रूपं किं, स्वीयं रूपं किम् इति तदर्थम् एकम् अत्र दृश्यते। सतो मूलम् अन्विच्छ इति। एवम् इयम् उपनिषत् अत्यन्त गहनं तत्त्वं बोधयति, संवादरूपेण, आख्यानरूपेण तथा महावाक्यरूपेण बोधयति। अनन्तरम् एवम् अग्रे गत्वा यथा वयम् 8माध्यायं गच्छामः, तत्र य आत्मा अपहत पाप्मा विजरो विमृत्युः विशोको विजिगित्सः अपिपासः सत्यकामः सत्यसङ्कल्पः इत्युक्त्वा सोऽन्वेष्टव्यः इति तस्य अन्वेषणं विहितम्। अतएव शङ्करभगवत्पादाः अपरत्र विधिच्छायानि दृश्यन्ते इति वदन्ति चेदपि अस्मिन् प्रसङ्गे तावत् नियमविधिरयम् इति वदन्ति स्पष्टं। न तु अपूर्वविधिः इति। अन्यत्र तावत् विधिमेव न स्वीकुर्वन्ति, परन्तु वदन्ति एवं स विजिज्ञासितव्यश्च स सर्वांश्च लोकान् आप्नोति इति। तादृशम् आत्मस्वरूपं बहुधा अस्याम् उपनिषदि प्रतिपादितं निर्वर्णितम् इति कारणेन वयम् एवम् अवगच्छामः यत् अस्याः उपनिषदः तात्पर्यं तावत् एकस्मिन् अद्वितीये आत्माभिन्ने ब्रह्मणि अस्ति। तद् एतादृशम् एकमेव अद्वितीयं, तदेव भारूपं सत्यसङ्कल्पं, पुनः तत् अन्वेष्टव्यं तद् विजिज्ञासितव्यम् इति उभयमपि अत्र विधिरूपेण दर्शितमिति कारणेन सर्वस्यापि मनुष्यस्य कृते जीवनस्य लक्ष्यम् अनया उपनिषदा उपदर्शितम् इति अहं भावयामि। अनन्तरं यः कश्चन अध्यात्ममार्गे अग्रे प्रवर्तितुम् इच्छति तस्य कृते इयम् उपनिषत् अवश्यमेव जीवातु भूता इत्यपि वक्तुं शक्यम् इति भावयामि। यथामति यथाशक्ति मया प्रतिपादितम्। उपनिषत्सु बहवो विषया भवन्ति, सर्वेपि सर्वदा सर्वैः ग्रहीतुं न शक्यन्ते। अतः ये उपनिषत्सु धर्मा ते महि सन्तु इति एतावन्मात्रमेव प्रार्थितुं वयं शक्नुमः। अपरत्र कालः प्रमाणमिति मत्वा एतादृशः उत्तमप्रसङ्गः कल्पितः। माम् अनुगृहीतवन्तः अस्माकम् आचार्याः नीलकण्ठं महोदयाः सर्वदा ते बहु स्निह्यन्ति, अकाण्ड प्रणयमपि दर्शयन्ति। अतः तेषाम् अधमर्णोऽहम् इति आदौ निवेद्य भवतः सर्वानपि पुनश्च प्रणम्य विरमामि। विस्तरात् नमो नमः। धन्याः वयं धन्याः। इदानीम् अस्माभिः किम् अवगतम् इत्युक्ते केवलं होराद्वये छान्दोग्योपनिषदः व्याख्यानं बहु क्लिष्टं भवति इति। क्लिष्टमेव सर्। अतः मम किन्तु छान्दोग्योपनिषदः सारं सर्वम् अपि अत्र उपस्थापितं भवता। महान् प्रमोदः। मम इच्छा अस्ति, किन्तु न जाने शक्नुमः वा न वा इति। एवम् एकमासपर्यन्तं वा मासपर्यन्तं प्रतिदिवसं यदि मधुसूदनः एकैकाम् उपनिषदं बोधयति चेत् उत्तमं भवति इति। अत्र तेलुगुभाषीयाः जनाः बहवः वर्तन्ते, ते अत्यन्तं श्रोतुकामाः वर्तन्ते। कदाचित् आनन्दः सर्, महान् आनन्दः।